इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झा। आदौ मुख्याः वार्ताः। फिनलैण्ड देशस्य राष्ट्रपतिः अलेक्जेंडर स्टब इत्यस्य आगमनं नवदिल्ली हेलेंसिकी इत्येतयोः सम्बन्धं नूतनाम् औन्नत्यं यच्छतीति प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तम्। पश्चिमेशिया क्षेत्रे द्वन्द्वः तीव्रः भवति, यतः इस्राएल देशः ईरान लेबनान देशयोः स्थानेषु लक्ष्यीकृत्य नूतनानि आक्रमणानि प्रारब्धवान्। ईरान देशे सहस्रतोऽप्यधिकाः नागरिकाः मारिताः सन्ति। क्षेत्रीय मध्य संघर्षे यूके फ्रांस देशौ साइप्रस क्षेत्रे युद्धपोतान् वायुरक्षा सामग्रीं च नियोजयतः। गल्फ प्रदेशात् विलम्बितान् यात्रिकान् आनेतुम् इंडियन एयरलाइन्स संस्थाभिः अद्य 58 विमानयानानि प्रचाल्यन्ते। वर्णपर्वणः होली उत्सवः सम्पूर्णे देशे उत्साहेन आचर्यते। अपि च क्रीडावार्तासु आईसीसी पुरुषाणां T20 इति विश्वचषक क्रीडायां दक्षिण अफ्रीका न्यूजीलैंड देशयोर्मध्ये अद्य सायंकाले कोलकाता नगरे प्रथमा उपान्त्यचक्रीय क्रीडा क्रीडिष्यते। अथ वार्ताः विशदीकृत्य। फिनलैण्ड देशस्य राष्ट्रपतिः अलेक्जेंडर स्टब इत्येषः अद्य प्रातः भारतस्य राजकीय यात्रायै नवदिल्लीं समागतवान्। नवदिल्लीम् आगत्य श्री स्टब इत्यसौ सामाजिकान्तर्जालीयपटले अवोचत् यत् तस्य यात्रया व्यापारक्षेत्रेण सह फिनलैण्ड भारतयोः मध्ये सम्बन्धः इतोपि सुदृढो भविष्यति। फिनलैण्ड देशस्य राष्ट्रपतेः स्वागतं कुर्वन् प्रधानमन्त्री श्री नरेन्द्र मोदी अवोचत् यत् तस्य यात्रया भारत फिनलैण्ड देशयोः सम्बन्धः नूतन औन्नत्यं निश्चप्रचं प्राप्स्यति इति। पश्चिमेशिया क्षेत्रे द्वन्द्वः तीव्रः अभवत्, यतः इस्राएल देशः ईरान देशस्य तेहरान नगरस्य बसेड् क्षेत्रे आन्तरिक सुरक्षाधिकारक केन्द्रेषु च अनेकानि आक्रमणानि अकरोत्। इस्राएल रक्षाबलैः सामाजिकमाध्यमे उक्तं यत् लक्ष्यीकृत आदेशकेन्द्राणि ईरान शासनेन सम्पूर्णे ईरान देशे नियन्त्रणं स्थापयितुम् उपयुज्यते इति। IDF इत्यनेन शासनस्य क्षिपणिप्रक्षेपकानि अन्यानि च प्रणाल्यः अपि प्रयुक्तानि। इस्राएल वायुसेनया अपि उक्तं यत् वायुसेनायाः विमानयानानि विरुध्य वायुरक्षाप्रणालीं प्रवर्तयन्तः ईरानी सैनिकाः निष्प्रभाविताः अभवन्। अमेरिका देशस्य मानवाधिकार वार्तावाहिनी अवदत् यत् फेब्रुवरी मासस्य 28 दिनाङ्कात् आरभ्य ईरान देशे 1100 प्रायः नागरिकाः मारिताः इति सूचितमस्ति। अमेरिका देशस्य केन्द्रीय रक्षाधिपतिः एडमिरल ब्रांड कपूर इत्ययम् अवदत् यत् अमेरिका देशः न स्थगितो भविष्यति, अथ च ईरान देशस्य प्रत्याक्रमण क्षमता द्रुतगत्या न्यूनी भवति इति। ईरान देशस्य इस्लामिक रेवोल्यूशन गार्ड्स कार्प्स इति संस्था अद्य अमेरिका देशस्य इस्राएल देशस्य लक्ष्यानामुपरि 17 आक्रमणानि आरभदति प्रेस टीवी इति संस्थया सूचितम्। IRGC इत्यस्य जनसम्पर्काधिकारी अन्यस्य चरणस्य अभियानस्य घोषणां कुर्वन् अवदत् यत् संयुक्तस्य इस्राएल US आक्रमणानन्तरं तत् क्षणमेव तस्य भूसेनाः सपाद 200तोऽप्यधिकान् आक्रमणान् शत्रोः अधिकृत भूमिषु US आधारस्थानेषु च लक्ष्यान् प्रति प्रक्षेपितवन्तः इति। सः अवोचत् यत् अनेकेषां भयोत्पादकसमूहानां मुख्यालयान् नाशयन् बालहत्यायाः आक्रमणकारिणां विरुद्धं IRGC इत्यस्य वीरसैनिकानां प्रथमानि कार्याणि आसन्, तानि च क्रियमाणानि सन्ति इति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः
आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। पश्चिमेशियायाः कतिपयक्षेत्रेषु कृताक्रमणानन्तरं ब्रिटेन फ्रांस देशौ साइप्रस क्षेत्रे युद्धपोतान् वायुरक्षाप्रणाल्यश्च नियोजयन्तौ स्तः इत्येषा सूचना सामाजिकप्रसारमाध्यमे ब्रिटिश प्रधानमन्त्री कीर स्टार्मर इत्यनेन दत्ता। सः अवदत् यत् ब्रिटेन देशः स्वस्य रक्षात्मककार्याणि निरन्तरं कुर्वन्नस्ति। तेनोक्तं यत् UK देशः ड्रोन प्रहारैः युक्तानि उदग्र विमानानि प्रेषयति, सहैव हि HMS डेग्रन् विमानानि अपि नियोजयति इति। फ्रेंच देशस्य राष्ट्रपतिः इमानुएल मैक्रोन इत्येषः अपि विमानवाहकं चार्ल्स डी गोल इत्यमुं भूमध्यसागरम् उद्दिश्य गन्तुम् आदिष्टवान्। अस्मिन् विषये सः अवोचत् यत् फ्रांस देशः सुरक्षायै क्षेत्रीय अखण्डतायै च अस्मिन् क्षेत्रे स्वसहयोगिभिः सह स्थितो वर्तते। इंडियन एयरलाइन्स इति संस्थया अद्य भारतस्य गल्फ प्रदेशस्य च मध्ये 58 विमानयानानि सञ्चालयितुं निश्चितं कृतमस्ति, येन वार्तमानिक संघर्षस्य कारणात् पश्चिमेशियादेशे विलम्बितानाम् अवरुद्धानां वा यात्रिकाणां सञ्चारः सुकरः भवेदिति। नागरिक विमानयान मन्त्रालयः एकस्मिन् वक्तव्ये अवदत् यत् भारतीय विमान संस्थाः अद्य 58 विमानयानानि सञ्चालयितुं योजनां कुर्वन्त्यः सन्ति, येषु इंडिगो संस्थायाः 30, एयर इंडिया संस्थायाः, एयर इंडिया एक्सप्रेस संस्थायाः च 23 विमानयानानि सन्ति। मन्त्रालयः अवदत् यत् पश्चिमेशियायाः केषुचित् भागेषु विकसितायाः वायुप्रदेशस्य स्थित्या सह अन्ताराष्ट्रिय विमान प्रचालनेषु तस्य प्रभावस्य च निरन्तरं निरीक्षणं कुर्वन्नस्ति इति। वर्णपर्व होलिकोत्सवः अद्य अशेषे हि देशे सोल्लासं समाचर्यते। एषः उत्सवः अशुभस्य उपरि शुभस्य विजयेन सह वसन्तकालस्य आरम्भमपि सूचयति। मध्यप्रदेशे पारंपरिक लोकगीतैः, सांप्रदायिक भोजैः, जीवंत लोकगीतैश्च चिह्नितः होली उत्सवः अत्यन्तम् उत्साहेन आचर्यते। हिमाचल प्रदेशे जनाः प्रातः कालादेव अबीर गुलाल इत्येतयोः लेपनेन परस्परम् अभिवादन पुरस्सरम् उत्सवमं समाचरन्तः सन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः, प्रधानमन्त्री नरेन्द्र मोदी च अस्मिन् अवसरे जनान् प्रति शुभाशयान् प्रेषितवन्तः। सामाजिक प्रसारमाध्यमे राष्ट्रपतिः अवदत् यत् वर्णपर्व जनानां जीवने प्रेम आशां च आनयति, ऐक्यं भ्रातृत्वं च सुदृढं करोति इति। उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः अवदत् यत् अयम् उत्सवः देशस्य समृद्ध परम्परासु गभीरतया निहितः वर्तते, तथा च एतत् भ्रातृत्वं, परस्परम् आदरं, सहभागी आनन्दं च प्रतिबिम्बयति, येन समाजस्य संरचनायाः सुदृढीकरणं भवति। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् होली पर्व सम्पूर्णं वातावरणं नूतनशक्त्या पूरयति इति। सः कामनाम् अकरोत् यत् वर्णपर्व प्रत्येकस्य जीवने सुखं, समृद्धिं, साफल्यं च आनयति इति। ICC पुरुषाणां T20 इति विश्व चषक क्रीडायाम् अद्य कोलकाता नगरस्य ईडन गार्डन्स इत्यत्र प्रथमायाम् उपान्त्यचक्रीय क्रीडायां दक्षिण अफ्रीका देशः न्यूजीलैंड देशेन सह क्रीडति। क्रीडा सायं 7 आरप्स्यते। श्वः मुम्बै नगरस्य वानखेड़े क्रीडाङ्गणे द्वितीयोपान्त्यस्पर्धायां भारतम् इंग्लैंड देशेन सह क्रीडिष्यति। एतयोः द्वयोः स्पर्धयोः विजेतारौ अहमदाबाद नगरस्य नरेन्द्र मोदी क्रीडाङ्गणे मार्च मासस्य 8 दिनाङ्के अन्तिमस्पर्धायां परस्परसामुख्यं करिष्यतः इति वार्ताः।